स्वामिनारायण सिद्धान्तकारिकाः मङ्गलधारा मङ्गलम् मङ्गलं सहजानन्दः श्रीहरिर्मङ्गलं शुभम् मङ्गलं नीलकण्ठो हि स्वामिनारायणः सदा आदौ भक्त्यङ्गजन्मा गहनवनगतिर्नीलकण्ठस्वरूपे सिद्धान्तस्थापनार्थं स्थितिमतिदयया सम्प्रदायप्रतिष्ठां कृत्वा यागानहिंसान् सहजसुखकरान् त्यागिनो मन्दिराणि प्राकट्यं ब्रह्मणि स्वं सकलजनहिते स्थापयन् धामयातः एको देवः स्वामिनारायणोऽयम् एको मन्त्रः स्वामिनारायणेति एको वेद्यः स्वामिनारायणोऽयम् एकोपास्यः स्वामिनारायणो नः अक्षरपुरुषोत्तमवन्दना स्वामिनारायणं नौमि यक्षरपुरुषोत्तमम् स्वामिनारायणौ नौमि यक्षरपुरुषोत्तमौ प्रमाणकारणं नौमि यक्षरपुरुषोत्तमौ मायामुक्ताधिपौ नौमि यक्षरपुरुषोत्तमौ सर्जनकारणं नौमि यक्षरपुरुषोत्तमौ सर्वान्तर्यामिणौ नौमि यक्षरपुरुषोत्तमौ जीवेश्वराधिपौ नौमि यक्षरपुरुषोत्तमौ साधनशक्तिदौ नौमि यक्षरपुरुषोत्तमौ परममुक्तिदौ नौमि यक्षरपुरुषोत्तमौ प्रत्यक्षमङ्गलं नौमि यक्षरपुरुषोत्तमौ सुधाशास्त्रसुलेखार्थं येनाहं प्रेरितो मुदा नारायणस्वरूपं तं प्रणौमि प्रमुखं गुरुम् यज्ञपुरुषस्तवः सिद्धान्तपुष्पसुफलामृतदिव्यगन्धी यस्माद्वसन्ततिलकश्च वसन्तजन्मा रूढो हि यज्ञपुरुषो भुवि तत्त्ववृक्षश्छन्दो वसन्ततिलका त्वरते सुगाने निश्चित्य ब्रह्मपरब्रह्मस्वरूपतत्त्वम् शास्त्राच्च सद्गुरुमुखात् स्वधिया स युक्तिं प्रायोजयत् सकलबुद्धिसुचातुरीं स्वां ब्रह्माक्षरस्य खलु डिण्डिमभव्यघोषे कोलाहलश्च कलहश्च कुकर्मघातः सोढः सुहासवदनेन प्रसादबुद्ध्या दुष्टा न क्वापि सरणि प्रतिकारभावात्
सिद्धान्तसत्यपरिरक्षणबद्धदृष्टेः ते पञ्च साधुनियमाननुपञ्च दिव्या ब्रह्माक्षरं तदधिपो हरिकृष्णदेवः एवं समादरधृतं परमुक्तिवर्त्मा ब्रह्माण्डजीवसकलभ्रमणाव्युदासे वार्तामुपासनपरां कुरुते नितान्तम् हृद्भेदिनीं हृदयनिर्झरणामृताढ्याम् अर्कागमावधितया गुरुगौरवेण ब्रह्माक्षरस्य पुरुषोत्तमसर्वकर्तुः श्रीवर्धमानपुरभोगवती तटस्थे वृत्तालयस्थितिमता हरिधामबद्धम् बोचासने प्रमुखतीर्थकृताकृतानि सारङ्गदुर्गनगरादिषु मन्दिराणि भिक्षाटनं प्रतिदिनं प्रभुरेकछत्रम् पाषाणद्रव्यसुजनातिविरक्तकालः न्यूनश्च साधु हरिभक्तगणस्तथापि संस्थामहोऽयमकरोत् सुविरूढमूलाम् विश्वेयुपासनविधे सुविकासहेतोरानन्दब्रह्म सततं सहजो हि योगी वात्सल्यमूर्तिसुखदश्च प्रसन्नचेतः स्वैक्येन दिव्यसुगुणैः परिचायितोऽस्ति नैकात्मनः परममोक्षपथं विनेतुं दीर्घेक्षणेन स्वधिया च विचक्षणोऽयम् उत्साहधैर्यकरुणारससन्निपातं योग्याशिषा मम गुरुं प्रमुखं चकार नारायणस्वरूपाभिध्यानम् नारायणस्वरूपोऽयं साक्षात् ब्रह्माक्षरं गुरुः गुणाढ्यः प्रमुखः प्रेष्ठो भक्त्याभिध्यायते मया ब्रह्मासि सच्चिदानन्दो निर्विकल्पसमाधिमान् निरंशो निर्विकारोऽसि देहावस्थापरस्तथा अनादिकालतः सर्वमायिकोपाधिवर्जितः पञ्चसुवर्तमानेषु नित्यमखण्डितस्थितिः स्थितप्रज्ञः परो योगी निवृत्तोऽसि प्रवर्तने ज्ञानवांश्च गुणातीतः प्रेष्ठोऽसि सर्वतो हरेः परमैकान्तिको भक्तो दिव्यभावरतः सदा निश्चयस्ते निरुत्थान उत्तमनिर्विकल्पकः ज्ञानयज्ञमयो नित्यं श्रीहर्याज्ञानुपालकः व्यत्येति त्वद्दिवारात्रं भगवत्कीर्तनादिषु श्रीहरिपरभावज्ञः सेव्योऽपि भगवानिव वर्तसे त्वं सदा दासः स्वामी सेवकभावतः परमात्मस्वरूपस्य
त्वं हि निश्चायको गुरुः अनादिकर्मजा माया त्वयैव तु विदार्यते यथावत् प्रभुमाहात्म्यं धर्म एकान्तिकस्तथा ब्रह्मभावः स्वसङ्गेन प्रस्थाप्यते मदात्मनि दिव्योऽसि मद्गुरुः साक्षात् त्वं परब्रह्मधारकः मोक्षो ब्राह्मी स्थितिश्चैव कराग्रे ते प्रसङ्गतः एवं ध्यात्वा त्वदाज्ञायाम् अनुवृत्तौ च वर्तनम् सर्वथा सर्वदा भूयात् प्रार्थये भद्रभावतः शुद्धभावेन यो भक्तो ब्रह्ममन्ता भवेद्हृदा साक्षात् कुर्यात् परं ब्रह्म ब्रह्मरूपे निजात्मनि अभ्यर्थना ब्रह्मज्ञानविचारचारुविषय ब्रह्माक्षराधीशयोः सिद्धान्ताञ्जनहेतुयज्ञपुरुषे ब्रह्मस्वरूपे पुनः ग्रन्थाज्ञाकरणप्रफुल्लप्रमुखे प्रत्यक्षनारायणे लेखारम्भमहोत्सवेऽभिरमतां दिव्यामतिर्मे शुभा गुरुरेव मम ध्यानं व्याख्यानं मे गुरुः सदा गुरुरेव मम ज्ञानं सुगानं गुरुरेव च महन्तस्वामिनं नौमि ब्रह्मविद्याप्रबोधकं निर्वैरं परमं शान्तं कृपालुं मे गुरुं प्रियम् शास्त्रे शास्त्रेति भक्त्या त्वदभिहितवरे सम्प्रदायार्थपुष्ट्यै वाक्ये वाक्ये त्वदीये सकलहितकरे सत्यसिद्धान्तदृष्ट्यै कार्ये कार्ये मदीये सततमहरहस्त्वत्सहत्वानुभूत्यै श्वासे श्वासे यभीक्ष्णं मम हृदयझरे वातु विश्वासनादः यदेव पठ्यते नित्यं लिख्यते यद्विमृश्यते सप्रमाणं सुयुक्त्या च निर्णीय प्रतिपाद्यते तत्तत्सिद्धान्तसर्वस्वं सम्प्रदायसुपोषणे द्रुमनिर्याससौरभ्यं प्रतिनाडीव वातु मे श्रीमहन्तस्वरूपे हि नारायणस्वरूपधीः जायतामिति भावोऽयं सुधाग्रन्थविलेखने तत्तत्प्रकरणौचित्याद् विषयबोधहेतुतः भाषितं यत्र भाष्ये तदेवेहापि योजितम् व्यर्था भविष्यन्ननु ब्रह्मविद्या ब्रह्मैव चेदत्र न प्राभविष्यत् भाग्यं खलु ब्रह्मपरश्च तस्मात् साक्षात् प्रभूतावथ सार्थिका सा
ब्रह्म ब्रह्म परो प्रमाणशतकैर्मायाधिपौ कीर्तितौ जीवात्मेश्वरकोटिवृन्दभरणौ सर्वात्मभूतौ शुभौ ब्रह्मात्मैक्यप्रसादितात्मविभवा यौ साधयन्ते मुदा दिव्यौ मुक्तिकरौ स्मरामि सनति ग्रन्थोद्यमे मङ्गलौ स्वामिनारायणेनेह सिद्धान्तो यः प्रकाशितः यश्चैव गुरुभिर्भूरि स्वोपदेशे दृढायितः तमेव सर्वथा ध्यात्वा परिशुद्धेन चेतसा कुर्वे भद्रेश दासोऽहं सुधाग्रन्थं सुधामयम् वचनामृतशास्त्रं यत् साक्षाद्धरि प्रबोधितम् उपनिषत् तथा गीता ब्रह्मसूत्रं तथैव च सिद्धान्तस्थापनायेदं प्रस्थानानां चतुष्टयम् प्राधान्येन तु शास्त्रेऽस्मिन् तत्र तत्र समादृतम् स्वाध्यायस्यानुकूल्याय मुहुरभ्यसनाय च श्लोकेषु सङ्ग्रहेणेह सिद्धान्तो ग्रथ्यते शुभः स्वामिनारायणमन्त्रार्थः श्रीहरिः सहजानन्दः स्वयमुपदिदेशयम् स्वामिनारायणं मन्त्रं गर्भितं ब्रह्मविद्यया अक्षरं ब्रह्म विज्ञेयं मन्त्रे स्वामीति शब्दतः नारायणेति शब्देन तत्परः पुरुषोत्तमः पञ्चतत्त्वप्रबोधनम् जीवस्तथेश्वरो माया ब्रह्म परमब्रह्म च नित्यः सत्यः सदैवैते मिथो भिन्नः स्वरूपतः स्वामिनारायणेनैवं पदार्थाः पञ्चकीर्तिताः यज्ज्ञानात् कृत्स्नतां याति ब्रह्मविद्यापवर्गदा ग्रन्थनामाभिधानतात्पर्यम् स्वामिनारायणः साक्षात् अक्षरपुरुषोत्तमः निर्णीतार्थो हि सिद्धान्तः सुधानामामृतं शुभम् सर्वेषां सन्निपातोऽत्र ग्रन्थे सुधामयस्ततः लभते पदवीं दिव्यां मर्त्यलोके सुधामयीम् स्वामिनारायणोक्तानां सिद्धान्तानां निरूपणात् सुधामयोपदेशानां ब्रह्मविद्याप्रबोधिनाम् स्वामिनारायणेत्यस्य ब्रह्मविद्यात्मकत्वतः यथोक्तेनाभिधानेन ग्रन्थोऽयं समलङ्कृतः सत्यसिद्धान्तसर्वस्वं सहजानन्दबोधितम् अभ्यलिखत् स्वयं पत्रे स्वाक्षरैः प्रमुखो गुरुः
पत्रव्याख्यानरूपोऽयं सुधाग्रन्थो हि केवलम् तदुपदेशवाक्यानां स्यान्मननमहोत्सवः।